ओम श्री गणेशाय नमः। अथ श्री सूर्यहृदय स्तोत्रम्। व्यास उवाच। अतोपतिष्ठेदादित्यमुदयन्तं समाहितं मन्त्रस्तु विविधैः सौरेरिं यजुषां सम्भवैः। उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्धनातेनैव मन्त्रतः। ॐ कद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे। नमस्ते गृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे। त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतम्। भूर्भुवः स्वस्तिमोङ्कारः सर्वरुद्रः सनातनः। पुरुषः सन्महोन्नतस्थं प्रणमामि कपर्दिनम्। त्वमेव विश्वं बहुधा जातयज्जायते च यत्। नमो रुद्राय सूर्याय त्वमहं शरणं गतः। प्रचेतसे नमस्तुभ्यं नमो मीडुष्टमायते। नमो नमस्ते रुद्राय त्वामहं शरणं गतः। हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः। अम्बिकापतये तुभ्यमुमायाः पतये नमः। नमस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने। विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोस्तुते। नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महन्तं परमेश्वरं। हिरण्यमये गृहे गुप्तमात्मानं सर्वदेहिनां। नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिम्। विश्वं पशुपतिं भीमं नरनारीशरीरिणं। नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वा स्तोमनुत्तमम्। प्रातःकाले च मध्याह्ने नमस्कुर्याद् दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय दुजातये। प्रदेयं सूर्यहृदयं ब्राह्मणातु प्रदर्शितं। सर्वपापप्रशमनं वेदसारसमुद्भवम्। ब्रह्मणानां हितं पुण्यमृषिसङ्गैर्निसेवितम्। अथागम्य गृहं विप्र समाचम्य यथाविधि। प्रज्वाल्य विधिवज्जुः या जातवेदसं। ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः। प्राप्यानुज्ञा विशेषण जुहुर्वा यथाविधि। पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचि। अनन्यमानसो वहिं जुह्यात् संयतेन्द्रियः। अतोपतिष्ठेदादित्यमुदयन्तं समाहितं मन्त्रस्तु विविधैः सौरेरिं यजुषां सम्भवैः। उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्धनातेनैव मन्त्रतः।
ॐ कद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते गृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतम् भूर्भुवः स्वस्तिमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोन्नतस्थं प्रणमामि कपर्दिनम् त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वमहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीडुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यमुमायाः पतये नमः नमस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महन्तं परमेश्वरं हिरण्यमये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिम् विश्वं पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वा स्तोमनुत्तमं प्रातःकाले च मध्याह्ने नमस्कुर्याद् दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय दुजातये प्रदेयं सूर्यहृदयं ब्राह्मणातु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्रह्मणानां हितं पुण्यमृषिसङ्गैर्निसेवितम् अथागम्य गृहं विप्र समाचम्य यथाविधि प्रज्वाल्यविहिं विधिवज्जुः या जातवेदसं ऋत्विक्पुत्रोत्पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञाविशेषण जुहुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लांबरधरः शुचि अनन्यमानसो वहिं जुह्यात् संयतेन्द्रियः अतोपतिष्ठेदादित्यमुदयन्तं समाहितं मन्त्रस्तु विविधैः सौरेरिं यजुषां सम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरम् कुर्वीत प्रणतिं भूमौ मूर्धनातेनैव मन्त्रतः ॐ कद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते गृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतम् भूर्भुवः स्वस्तिमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोन्नतस्थं प्रणमामि कपर्दिनम्
त्वमेव विश्वं बहुधा जात यज्जायते च यत् नमो रुद्राय सूर्याय त्वमहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीडुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यमुमायाः पतये नमः नमस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महन्तं परमेश्वरं हिरण्यमये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिम् विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वा स्तोमनुत्तमं प्रातःकाले च मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय दुजातये प्रदेयं सूर्यहृदयं ब्राह्मणातु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्रह्मणानां हितं पुण्यमृषिसङ्गैर्निसेवितम् अथागम्य गृहं विप्र समाचम्य यथाविधि प्रज्वाल्यविहिं विधिवज्जुः या जातवेदसं ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञाविशेषण जुहुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लांबरधरः शुचि अनन्यमानसो वहिं जुह्यात् संयतेन्द्रियः अतोपतिष्ठेदादित्यमुदयन्तं समाहितं मन्त्रस्तु विविधैः सौरेरिं यजुषां सम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरम् कुर्वीत प्रणतिं भूमौ मूर्धनातेनैव मन्त्रतः ॐ कद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते गृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतम् भूर्भुवः स्वस्वस्तमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोन्नतस्थं प्रणमामि कपर्दिनम् त्वमेव विश्वं बहुधा जात यज्जायते च यत् नमो रुद्राय सूर्याय त्वमहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मीडुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यमुमायाः पतये नमः
नमस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महन्तं परमेश्वरं हिरण्यमये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिम् विश्वं पशुपतिं भीमं नरनारीशरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वा स्तोमनुत्तमं प्रातःकाले च मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय दुजातये प्रदेयं सूर्यहृदयं ब्राह्मणातु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्रह्मणानां हितं पुण्यमृषिसङ्गैर्निसेवितम् अथागम्य गृहं विप्र समाचम्य यथाविधि प्रज्वाल्यविहिं विधिवज्जुः या जातवेदसं ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञाविशेषण जुहुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लांबरधरः शुचि अनन्यमानसो वहिं जुह्यात् संयतेन्द्रियः